शिक्षकांचे मनापासून आभार। काही क्षणात अजून शाळा येतात असलेल्या पाहुण्यांना नम्र विनंती आहे की आपण पठणास प्रारंभ करणार आहोत। हॅलो, मुलींना विनंती आहे, या उजव्या बाजूच्या मुली जिथे कॅमेरा दिसतोय आपल्या हातातला पॅम्पलेट त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्तुतोऽसि नित्यम् अनुस्वारश्चान्त्यरूपम् विद्युरुत्तररूपम् नादसत्तल्लम्बोदरम् शूर्पकर्णकम् रक्तवाससम् रक्तकण्डहानुरक्त्यम् लक्ष्मी अवत्वं माम् अवत्वं सच्चिदानन्दात्मियोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विद्यातीतः त्वं मूलाधारस्थितोऽसि नित्यम् त्वं शक्तिक्रियात्मकः त्वान्वर्णाजं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसिदम् तारेण रुद्धम् एतत्तमनुस्वरूपम् तकारः पूर्वरूपम् अकारणवंशी निचुदत्तायत्रीचण्डा गणपतिदेवता ॐ गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणम्